नित्यवर्णे तपसोऽधि जातो वनस्पतिस्तव वृक्षोऽध बिल्वः तस्य फलान्तपसानदन्तमायान्तरायाश्च बाह्या लक्ष्मीः उपैतुमान् देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिम् ददातु मे क्षुत्पिपासामलान् ज्येष्ठाम् लक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिम् च सर्वान् निर्णत मे गृहात् गन्धद्वारान्तराधर्षान् नित्यपुष्टाङ्करीष्णीः लक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिम् च सर्वान् निर्णत मे गृहात् गन्धद्वारान्तराधर्षान् नित्यपुष्टाङ्कमशीमहि पशूनागुरूपमन्नस्य मयि श्रीः सृजताम् यशः कर्तमेन प्रजा भूता मयि सम्भव कर्तमः श्रियम् वासय मे कुले मातरम् पद्ममालिनीम् दास्योश्वान् विन्देयम् पुरुषानः यश्रुतिः प्रयुतो भूत्वा जुहुजाधाज्यमन्वहम् श्रियः पञ्चदशर्चम् च श्रीकामः सततम् जपेत् आनन्दः कर्तमश्चैव चिक्लीत इति विश्रुताः हृयस्तेऽत्र यः पुत्राः स्वयम् श्रीरेव देमहे धनमग्निर्धनम् वायुर्धनम् सूर्योधनम् वसुः धनमिन्द्रो बृहस्पतिर्वृणम् धनमश्नुते वैनतेज सोमम् पिब पुत्रः सोमम् धनस्य सोमिनो मह्यम् ददातु सोमाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयातु अदितिर्देवा गन्धर्वाः मनुष्याः पितरोऽसुरास्तेषागो सर्वभूतानां लक्ष्मीर्निहिताधिवाची महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयातु ॐ भूमिर्भुवनाद्यौर्वृणान्तरिक्षम् महित्वा उपस्थे ते देव्यजो देवी मह्यङ्गी महोधरणी महोध्यतिष्ठतु शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी इन्द्रपत्नीं